देव्यै नमः। ब्रह्मलीन श्री स्वामी ओंकारानंदाय नमः। Today you are going to learn Bhagavad Gita chapter 5 Karma Sannyasa Yoga shloka numbers 1 to 5. Om Shri Paramatmane Namaha. Om Shri Paramatmane Namaha. Atha Karma Sannyasa Yogo Nama. अथ कर्म संन्यास योगो नाम पंचमोऽध्यायः। पंचमोऽध्यायः। अर्जुन उवाच अर्जुन उवाच संन्यासं कर्मणां कृष्ण संन्यासं कर्मणां कृष्ण संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि पुनर्योगं च शंससि पुनर्योगं च शंससि यच्छ्रेययेतयोरेकम् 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 तन्मे ब्रूहि सुनिश्चितम् तन्मे ब्रूहि सुनिश्चितम् तन्मे ब्रूहि सुनिश्चितम्। Let us chant together. Sannyasam कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेययेतयोरेकम् तन्मे ब्रूहि सुनिश्चितम्। Now you chant. संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेययेतयोरेकम् तन्मे ब्रूहि सुनिश्चितम्। Listen to me. Sannyasam karmanam Krishna punaryogam cha shamsasi yachreyayetayorekam tanme bruhi sunishchitam. Shloka number 2. Repeat after me. Shri Bhagavan Shri Bhagavan Uvacha Sannyasa karma yogascha Sannyasa karma yogascha Sannyasa karma yogascha Nishreyasa karavubhau Nishreyasa karavubhau Nishreyasa karavubhau Tayostu karma sannyasat Tayostu karma sannyasat Tayostu karma sannyasat Karma yogo vishishyate Karma yogo vishishyate Karma yogo vishishyate. Let us chant together. Sannyasa karma yogascha Nishreyasa karavubhau Tayostu karma sannyasat Karma yogo vishishyate. Now you chant. Sannyasa karma yogascha Nishreyasa karavubhau Tayostu karma sannyasat Karma yogo vishishyate. Listen to me. Sannyasa karma yogascha Nishreyasa karavubhau Tayostu karma sannyasat Karma yogo vishishyate. Shloka number 3. Repeat after me.
ज्ञेयः स नित्यसन्न्यासी ज्ञेयस्य नित्यसन्न्यासी ज्ञेयस्य नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति यो न द्वेष्टि न काङ्क्षति यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो निर्द्वन्द्वो हि महाबाहो निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सुखं बन्धात् प्रमुच्यते सुखं बन्धात् प्रमुच्यते Let us chant together. ज्ञेयस्य नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते Now you chant. ज्ञेयस्य नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते Listen to me. ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते. Shloka number 4. Repeat after me. सांख्ययोगो पृथग्बालाः सांख्ययोगो पृथग्बालाः सांख्ययोगो पृथग्बालाः प्रवदन्ति न पण्डिताः प्रवदन्ति न पण्डिताः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् एकमप्यास्थितः सम्यक् एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् उभयोर्विन्दते फलम् उभयोर्विन्दते फलम् Let us chant together. सांख्ययोगो पृथग्बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् Now you chant. सांख्ययोगो पृथग्बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् Listen to me. सांख्ययोगो पृथग्बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्. Last shloka of the day. Shloka number 5. यत्साङ्ख्यै प्राप्यते स्थानम् यत्साङ्ख्यै प्राप्यते स्थानम् यत्साङ्ख्यै प्राप्यते स्थानम् तद्योगैरपि गम्यते तद्योगैरपि गम्यते तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च एकं साङ्ख्यं च योगं च एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति यः पश्यति स पश्यति यः पश्यति स पश्यति Let us chant together. यत्साङ्ख्यै प्राप्यते स्थानम् तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति Now you chant. यत्साङ्ख्ये प्राप्यते स्थानम् तद्योगैरपि गम्यते
एकं सांख्यं च योगं च यः पश्यति स पश्यति. Listen to me. Yat sankhya prapyate sthanam tadyogairapi gamyate. Ekam sankhyam cha yogam cha yah pashyati sa pashyati. Now listen to all the 5 shlokas of the day. Arjuna vacha Sanyasam karmanam Krishna Punaryogam cha shamsasi Yat shreyayetayorekam Tanme bruhi sunishchitam. Shri Bhagavan vacha Sannyasa karma yogascha निःश्रेयसकरावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते. ज्ञेयः नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते. सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्. यत् सांख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते. एकं सांख्यं च योगं च यः पश्यति स पश्यति. Arjuna said, O Krishna, you praise renunciation of actions, Sankhya Yoga, and then of its selfless performance, Karma Yoga. Tell me conclusively that one which is better of the two. Lord Krishna said, both Sankhya Yoga and Karma Yoga lead to the highest bliss. Of the two, Karma Yoga is better than renunciation of work. O Arjuna, know him to be ever renouncer who neither hates nor desires, free from the pairs of opposites, and is free from bondage of work with ease. The ignorant speak that Sankhya Yoga and Karma Yoga as separate, not the learned. He who is duly devoted in one attains the fruit of both. That place which is attained by the Sankhyas is attained by the Karma Yogis also. He who sees Sankhya and Karma Yoga as one, he sees rightly. अर्जुन बोले, हे कृष्ण, आप कर्मों का स्वरूप से त्याग करने की और फिर कर्मयोग की प्रशंसा करते हैं। अतः इन दोनों साधनों में जो एक निश्चित रूप से कल्याणकारक हो, उसको मेरे लिए कहिए। श्री भगवान बोले, संन्यास यानी सांख्य योग और कर्मयोग दोनों ही कल्याण करने वाले हैं, परंतु उन दोनों में भी सांख्य योग से कर्मयोग श्रेष्ठ है। हे महाबाहो, जो मनुष्य न किसी से द्वेष करता है और न किसी की आकांक्षा करता है, वह कर्मयोगी सदा सन्यासी समझने योग्य है, क्योंकि द्वंद्वों से रहित मनुष्य सुखपूर्वक संसार बंधन से मुक्त हो जाता है। बेसमझ लोग सांख्य योग और कर्म योग को अलग अलग फल वाले कहते हैं, न कि पंडित जन, क्योंकि इन दोनों में से एक साधन में भी अच्छी तरह से स्थित मनुष्य
दोनों के फल प्राप्त कर लेता है। सांख्य योगियों के द्वारा जो तत्व प्राप्त किया जाता है, कर्म योगियों के द्वारा भी वही प्राप्त किया जाता है। अतः जो मनुष्य सांख्य योग और कर्म योग को फल रूप में एक देखता है, वही ठीक देखता है।